श्री आञ्जनेय अष्टोत्तरशतनामावली ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदाय नमः ॐ अशोकवनिकाच्छेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमोक्त्रे नमः ॐ रक्षोविद्वंसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशनाय नमः परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातदृमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वमन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः पि नमः ॐ भविष्यचतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलद्वालसन्नद्धलम्ब नमः ॐ मानहसिकोज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोक् े नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारकाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ अज्रकायाय नमः ॐ महाद्युतये नमः ॐ चिरजीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः अक्षहन्त्रे नमः ॐ कमलनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महापतसे नमः ॐ लङ्किनीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमादनशैलस्थाय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ वीरार्चिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ पार्थिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महारावनमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ॐ नवव्याकृति पंडिताय नमः ॐ चतुर्बाहवे नमः न बन्धये नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनगाहर्त्रे नमः ॐ शुचये नमः ॐ वाग्मिने दृढव्रताय नमः ॐ कालनेमि प्रथनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्ठमदापहृते नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः सीतान्वेषणपण्डिताय नमः ॐ वज्रधंष्ट्राय नमः ॐ वज्रणकाय नमः ॐद्रवीर्यसमुद्भवाय नमः ॐ नमः ॐ ब्रह्मास्त्रविनिवारकाय नमः ॐ पार्थध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेतश्रीरामपादसेवाधुरन्धराय नमः ॐ श्रीहनुमन्ताय नमः